श्रीगुरुभ्यो नमः। मुखन्ते सह्यादत् सदय हृदयन्ते नरहरेः पुरेस्यान्ध्रेनाभिः प्रपदलयुगलं प्राच्य विषये अये कृष्णे दः प्रदिथ निहरूपं मुनिमते नमः श्रीकृष्णते जय समित कृष्णे गुरुमते। कुरूपुरस्तोत्रम्। कृष्णायत्र प्रवहति वेण्या निरन्तरम् अपारो महिमा तस्या दुर्लभोऽन्यत्र भूतले यं यं चिन्तयते तं तं प्राप्नोति क्षेत्रदर्शनात् श्रीगुरुर्वसतिर्यत्र कामधेनुस्तु तत्र हि नारायणो अत्र वसति सर्वत्रापि त्रिमूर्तिधृक् ब्रह्म विष्णीश्वरो वैः ससर्गस्थितिविनाशकृत् आस्ते त्रिमूषद्यापि भक्तानामीहितार्थतः श्रीपादोदृश्यरूपेण तत्र तिष्ठति सर्वदा श्रीपादमत्र यो भक्त्या भजन्ति श्रद्धया मजसा ते कन्यापुत्रलक्ष्म्यादिभाजोभीष्टं लभन्ति हि कार्यर्थमवतीर्णोऽपि गुप्तरूपेण चात्र हि कुरुक्षेत्रे निवसति स्वभक्तवरदो विभुः श्रीगुरुर्यत्र वसति स्थानस्यापि च तस्य तु विचित्रं महिमानं नो वक्तुं शक्नोमि कार्यतः।